सर्वेभ्यः नमो नमः, सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे नाट्यावतार नाम अन्तिम अध्यायम् अर्थात् 36तम अध्यायं शृणुमः। अथात्रेयो वसिष्ठश्च पुलस्त्यः पुलः क्रतुः अंगिरा गौतमोऽगस्त्यो मनुरायुस्तथात्मवान् विश्वामित्रस्थूलशिरा संवर्तः प्रमतिर्दमः उशना बृहस्पतिर्व्यासश्च्यवनः काश्यपो ध्रुवः दुर्वासाजमदग्निश्च मार्कण्डेयोऽधगालवः भरद्वाजश्च रैभ्यश्च यवक्रीतस्तथैव च स्थूलाक्षः सकलाक्षश्च कण्वो मेधातिथिः कुशः नारदः पर्वतश्चैव सुधर्मा चैकधन्विनौ निष्ट्यूतिर्भवनो धौम्यः शतानन्दो कृतप्रणः जामदग्न्यस्तथा रामः कचश्चेत्येवमादयः। एवं तु मुनयः श्रुत्वा सर्वज्ञं भरतं ततः पुनरुजुरिदं वाक्यं कुतूहलपुरोगमाः। यस्त्वया गदितो ह्येष नाट्यवेदपुरातनः एकचित्तैः स चास्माभिः सम्यक् समुपधारितः एकश्च संशयोऽस्माकं तन्नो व्याख्यातुमर्हसि को वान्यो नाट्यवेदस्य निश्चयं वक्तुमर्हति। न वयं परिहासेन न विरोधेन नेर्ष्यया पृच्छामो भगवन्नाट्यम् उपदेशार्थमेव नाट्यमुपदेशार्थमेव तु अस्माभिश्च तदानोक्तं कदाचिदो भवेदिति। इदानीं तूपशिक्षार्थं नाट्यगुह्यं निदर्शय। लोकस्य चरितं नाट्यम् इत्यवोचस्त्वमीदृशं शेषाणां लोकगुह्यानां निश्चयं वक्तुमर्हसि। लोकस्य कस्य चरितं पूर्वरङ्गे द्विजर्षभ किमर्थं पूज्यते ह्येष प्रयुक्तः किं करिष्यति। कस्माच्चैष पुनः शौचं शुचिश्चरति सूत्रधृक् कथमुर्वीतले नाट्यं स्वर्गान्निपतितं विभो। कथं तवायं वंशश्च नडसज्ञः प्रतिष्ठितः सर्वमेव यथा तत्त्वं कथयस्व महामुने। तेषां तु वचनं श्रुत्वा मुनीनां भरतो मुनिः प्रत्युवाच पुनर्वाक्यं गुह्यर्थाभिनयं प्रति। भरत उवाच ब्रवीमि वः कथां गुह्यां यन्मां पृच्छथ सुव्रताः पूर्वरङ्गविधानस्य तां च मे सन्निबोधत। प्रोक्तवानस्मि यत्पूर्वम् अहं विघ्ननिबर्हणं तस्यानुबन्धेन मया पूर्वरङ्गः प्रकीर्तितः। शास्त्राणां प्रतिकारार्थं शरीरावरणं तत् यथा यथा सर्वगतं पापं हुतेनैव प्रशाम्यति। एवं जप्यैश्च होमैश्च देवताभ्यर्चनेन च सर्वादोद्यनिनादैश्च
तथा गीतस्वनेन च स्तुत्या शीर्षनैः शान्तैः कर्मभावानुकीर्तनैः मया पापापहरणे कृते विघ्ननिबर्हणे स्तुतिगीताभिसंहृष्टैर्देवैरभिहितोऽस्म्यहं देवतासुरमानन्द्य यस्माल्लोकं च नन्दति तस्मादयं प्रयोगस्तु नाम्दीनाम भविष्यति गीतवाद्यानुनादी च यत्र काकुस्वरः शुभः तस्मिन् देशतु पापघ्नो माङ्गल्यश्च भविष्यति यावत्तु पूरयेद्देशं ध्वनिर्नाट्यसमाश्रयः न स्थास्यन्ति हि रक्षांसि न च विघ्नविनायकाः आवाहे च विवाहे च यज्ञे नृपतिमङ्गले नान्दीशब्दमुपश्रुत्य हिंस्रा नश्यन्ति चैव हि पाठ्यं नाट्यं तथा गानं चित्रं वादित्रमेव च वेदमन्त्रार्थवचनैः समं ह्येतत् भविष्यति श्रुतं मया देवदेवा तत्त्वतः शङ्करादितं स्नानजप्यसहस्रेभ्यः पवित्रं गीतवादितं यस्मिन् भवत्येष गीतावाद्यध्वनिः शुभः भविष्यत्यशुभं देशे नैव तस्मिन् कदाचन एवं पूजाधिकारार्थं पूर्वरङ्गः कृतो मया नानास्तुतिकृतैर्वाक्यैर्देवताभ्यर्चनेन च यतोऽभिवन्दनं क्लिष्टं शिष्टं यद्रङ्गमण्डले तदस्तस्य हि तच्चौचं विहितं रङ्गमण्डले शौचं कृत्वा यतो मन्त्रपूजनं जर्जरस्य तु उच्यते पूर्वरङ्गेऽस्मिन् तस्मात् शौचं प्रकीर्तितम् यथावतारितं चैव नाट्यमेतन्महीतले वक्तव्यं सर्वमेतद्धि न शक्यं विनिगूहितुं ममैते तनया सर्वे नाट्यवेदमदान्विताः सर्वलोकं प्रहसनैर्बाधन्ते नाट्यसंश्रयैः कस्यचित् त्वथकालस्य शिल्पकर्मसमाश्रयं ऋषीणां न्यङ्गकरणं कुर्वद्भिर्गणसंश्रयम् अश्राव्यं सुदुराचारं ग्रामधर्मप्रवर्तनं निष्ठुरं चाप्रशस्तं च काव्यं संसति योजितं तच्छ्रुत्वा मुनयः सर्वे भीमरोषप्रकम्पिताः ऊचुस्तान् भरतान् सर्वान् निर्दहन्त इवाग्नयः मातावद्भो द्विजायुक्तम् इदमस्तद्विडम्बनम् को नामायं परिभवः किं वा नास्मासु सम्मतम् यस्माज्ञानमदोन्मत्ता वित्थानविनयान्विताः तस्मादेतद्धि भवतां कुज्ञानं नाशमेष्यति ऋषीणां ब्राह्मणानां च समवायसमागताः निर्ब्रह्माचरणा भूत्वा
शूद्राचारा भविष्यथ अपाङ्क्तेयः कुत्सिताश्चावमा एव भविष्यथ यश्च वो भविता वंशः सर्वाशौचो भविष्यति ये च वो वंशजास्तेऽपि भविष्यन्त्यथ नर्तकाः परोपस्थानवन्तश्च सस्त्रीबालकुमारकाः शापं दत्तं तथा ज्ञात्वा सुतेभ्यो मे तदासुराः सर्वे विमनसो भूत्वा तान् ऋषीन् समुपस्थिताः तावद्भिश्च ततः प्रोक्तं देवैशक्रपुरोगमैः इदानीं दुःखमुत्पन्नं नाट्यमेतदिनक्ष्यति ऋषिभिश्च ततः प्रोक्तं न चेदद्विनशिष्यति शेषमन्यत्तु यत्प्रोक्तं सर्वमेतद्भविष्यति एतत् श्रुत्वा तु वचनं मुनीनामुग्रतेजसां विषण्णास्ते सुता सर्वे पुनरात्मवधैषिणः प्रोक्तवन्तश्च मां पुत्रास्त्वयाहो नाशिता वयम् अनेन नाट्यदोषेण शूद्राचारा हि यत्कृताः मयापि सान्त्वयित्युक्ता मा शोकं व्रजतानखाः कृतान्तविहितोऽस्माकं नूनमेष विधिः सुताः मुनीनां न मृषा वाक्यं भविष्यति कदाचन निधने तु मनो मा भूत्युष्माकम् इति सान्त्विताः जानीध्वं तत्तथा नाट्यं ब्रह्मणा सम्प्रवर्तितं ऋष्येभ्यश्च तदन्येभ्यः प्रयच्छामः प्रयोगतः मा वै प्रणश्यतामेतन्नाट्यं दुःखप्रवर्तितं महाश्रयं महापुण्यं वेदाङ्गोपाङ्गसम्भवम् अप्सरोभ्य इदं चैव यथा तत्त्वं यथा श्रुतं नाट्यं दत्त्वा ततः सर्वे प्रायश्चित्तं चरिष्यथ कस्यचित्त्वथ कालस्य नहुषो नाम पार्थिवः प्राप्तवान् देवराज्यं हि नयबुद्धिपराक्रमैः प्रशशास तदा राज्यं देवैर्व्युष्टिमवाप्नुवन् गान्धर्वं चैव नाट्यं च दृष्ट्वा चिन्तामुपागतः न स चिन्तयित्वा मनसा कथमेष गृहे मम नाट्यप्रयोगो हि भवेदिति सादर एव सन् कृताञ्जलिः प्रयोगार्थं प्रोक्तवांस्तु सुरान् नृपः इदमप्सरसामिद्धं नाट्यं भवतु मे गृहे प्रत्यक्तश्च ततो देवैर्बृहस्पतिपुरोगमैः दिव्याङ्गनानां नैवेह मानुषैः सह सङ्गतिः हितं पथ्यं च वक्तव्यो भवान् स्वर्गाधिपो हि यत् आचार्यस्तत्र गच्छन्तो गत्वा कुर्वन्तु ते प्रियं प्रोक्तवांस्तु ततो मां तु नृपतिः सकृताञ्जलिः इदमिच्छामि भगवन् नाट्यमुक्त्यां प्रतिष्ठित पूर्वमाचार्यकं चैव भवता हि प्रतिश्रुतं
युक्तभावात्वितं लब्धं त्वत्सकाशाद्विजोत्तमा पितामहगृहे स्मागमे ददन्तपुरी जने पितामहक्रियायुक्तमुर्वश्या सम्प्रवर्तितम् तस्या प्रनाशशोकेन ह्युन्मादोपहतेन्द्रपि विपन्नेन्दः पुरजने पुनर्नाशमुपागतं प्रकाशमेतदिच्छामो भूयस्तत्सम्प्रवर्तितं तिथियज्ञक्रियास्वेतद्यथा स्यान्मङ्गलैः शुभैः तस्मिन् मम गृहे बन्धं नानाप्रकृतिसंश्रयं स्त्रीणां ललितविन्यासैर्यशो वः प्रथयिष्यति तथास्त्विनि मया प्रोक्ता नहुषः पार्थिवस्तदा सुताश्च हूय सम्प्रोक्ता सामपूर्वं सुरैः सह अयं हि नहुषो राजा याचते नः कृताञ्जलिः गम्यतां सहितैर्भूमिं प्रयोक्तुं नाट्यमेव हि करिष्यामश्च शापान्तमस्मिन् सम्यक् प्रयोजिते ब्राह्मणानां नृपाणां च भविष्यधनकुत्सिताः तत्र गत्वा प्रयुज्यध्वं प्रयोगान् वसुधातले न शक्यं चान्यथा कर्तुं वचनं पार्थिवस्य हि अस्माकं चैव सर्वेषां नहुषस्य महात्मनः आप्तोपदेशसिद्धं हि नाट्यं प्रोक्तं स्वयंभुवा शेषं प्रस्तारतन्त्रेण कोहलः कयिष्यति प्रयोगान् कारिकाश्चैव निरुक्तानि तथैव च अप्सरोभिरिदं शास्त्रं क्रीडनीयकहेतुकम् अधिष्ठितं मया स्वर्गे स्वातिना नारदेन च ततस्ते वसुधां गत्वा नहुषस्य गृहे द्विजाः स्त्रीणां प्रयोगं बहुधा बद्धवन्तो यथाक्रमम् तत्र चोत्पाद्यते पुत्रा मानुषीषु ममात्मजाः बद्धवन्तोऽधिकं स्नेहं तासु तेषु द्विजोत्तमाः पुत्रानुत्पाद्य बद्ध्वा च प्रयोगं ते यथाक्रमं ब्रह्मणा समनुज्ञाताः प्राप्ता स्वर्गं पुनः सुताः एवमुर्वीतले नाट्यं शिष्यै समवतारितं भरतानां च वंशोऽयं भविष्यंश्च प्रवर्तितः कोहलादिभिरेवं तु वात्स्यशाण्डिल्यदत्तिलैः मर्त्यधर्मक्रियायुक्तैः कञ्चित् कालमवस्थितैः एतच्छास्त्रं प्रणीतं तु नराणां बुद्धिवर्धनं त्रैलोक्यस्य क्रियोपेतं सर्वशास्त्रनिदर्शनं माङ्गल्यं ललितं चैव ब्रह्मणो वदनोद्भवं य इदं शृणुयान्नित्यं प्रोक्तं चेदं स्वयंभुवा कुर्यात् प्रयोगं यश्चैव कुर्यात्प्रयोगमिश्चैवम् अथवाधीतवान् नरः यागदर्वेदविदुषां यागदर्यज्ञकारिणां यागदर्दानशीलानां तां गतिं प्राप्नुयाद्धि सः दानधर्मेषु सर्वेषु कीर्त्यते तु महत्फलं प्रेक्षणीयप्रदानं हि
सर्वदानेषु शस्यते तथा गन्धमाल्येन देवास्तुष्यन्ति पूजिताः यथा नाट्यप्रयोगस्थैर्नित्यं तुष्यन्ति मङ्गलैः गान्धर्वं चेह नाट्यं च यः सम्यक् परिपालयेत् लभते सद्गतिं पुण्यां समं ब्रह्मर्षिभिर्नरः एवं नाट्यप्रयोगे बहुविधिविहितं कर्मशास्त्रं प्रणीतं नोक्तं यच्चात्र लोगादनुकृतिकरणात् संविभाव्यं विधिज्ञैः किञ्चान्यत् सस्य पूर्णा भवतु वसुमती नष्टदुर्भिक्षरोगा शान्तिर्गो ब्राह्मणानां भवतु नरपति पातु पृथ्वीं समग्राम् इति भारतीय नाट्यशास्त्रं समाप्तम्। धन्यवादः।